नमस्कार। संस्कृत सप्ताह उपलक्षे अहम् वदामि विद्वान् सर्वत्र पूज्यते विद्या ददाति विनयम्। दिस मीन्स अ स्कॉलर इज ऑलवेज रेस्पेक्टेड ऑल ओवर द वर्ल्ड। अ पर्सन विद नॉलेज एंड विजडम शुड बी एज हम्बल एज अ फ्रूट लेमन ट्री। सो डियर स्टूडेंट्स, इफ यू गेन नॉलेज you are not supposed to boast about it, rather be as humble, as decent and as disciplined as a fruit little tree which always bows down, it never boasts. So I hope you all will be like that, like a fruit little tree which is always looking down, never looking up. Thank you. On account of this Sanskrit week, we are privileged that staff members of our Sanskrit department of the school is taking so much of initiative to make it a grand success. So on this account, I just want to say that Vidyamani Siddhanti Karani Nam Unadatrihi. So what I want to say that success never comes without effort. So, and that is no problem without any solution. So this is why I will just say that on this account that where there is a will, there is a way. So I just say that we the teachers, we the students, we have to should be a collaborative effort to get success, and we have to find out the ways and means where we face some sort of hardship to get it to the last progress. Thank you. प्रभातम् सर्वेभ्यो नमो नमः। बक्सी जगबंध इंद्राजी मध्यम विद्यालयस्य संस्कृत शिक्षयित्री जस्मिता मिश्रा अहम् अस्मि। अद्य संस्कृत दिवसः भवति। श्रावण मासस्य पूर्णिमायां तिथौ वयं संस्कृत दिवस रूपे पालयामः। अस्मिन् दिवसे वेदपाठस्य शुभारम्भः अभवत्। गुरुकुले छात्राः पाठनम् आरम्भम् अकरोत्। अतः सर्वकारेण 1969 तमे वर्षे इयं दिवसं संस्कृतदिवसरूपे अघोषयत्। समुपसर्ग क्रुधातोः तप्रत्यये संस्कृतशब्दः निष्पर्णः, यस्य अर्थं भवति शुद्धं मार्जितं परिष्कृतं वा। इयं भाषा देवभाषा इति कथ्यते। अस्याः वाणी गीर्वाणवाणी भवति। सर्वकारेण अस्य महत्त्वम् अनुभवन्ति। अतः सर्वकारस्य विभिन्न विभागे इयं लिखितम् अस्ति। मुद्रायाः अधम लिखितं सत्यमेव जयते। दूरदर्शने चिह्नस्वरूपम् अस्ति सत्यं शिवं सुन्दरम्। अस्माकं एनसीईआरटी पुस्तकस्य अधः लिखितं विद्यया अमृतम् अश्नुते। लोकसभा आयोगस्य सचिवस्य आसनस्य उपरि लिखितं अयं निजो परवेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। अतः सर्वे संस्कृतस्य महत्त्वम् अनुभवन्ति। जयतु संस्कृतं, जयतु भारतं। धन्यवादः। नमो नमः। अहं सुनीता मिश्रा, संस्कृत अध्यापिका। अद्य संस्कृतदिवसस्य अवसरे सर्वेषां मम हार्दिक अभिनन्दनं ज्ञापयामि। इदानीं मम इच्छा भवति यत् मम कामना भवति यत् एषा कोरोना महामारी कवलतः महेश्वरः अस्मत् रक्षतु। सर्वे भवन्तु।